वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतमस्ति। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगौलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। सम्प्रति भवतां कृते परम लघु मंजूषायां कारक निरूपणाख्ये प्रकरणे तत्र कारकस्य परिचय नामकः पाठः अद्य अध्याप्यते मया। तत्र मुख्याः अंशाः भवन्ति षट् कारकाणि इति। कारकाणां षण्णां तत्र विभागः कृतः वर्तते। ततः कारकस्वरूपं किम्, अनन्तरं कर्तृत्वविचारः, ततः प्रथमायाः कारकविभक्तित्वसम्पादनं, संबोधन विभक्त्यर्थ विचारः, तस्याः अनुवाद विषयत्वं, कारक विभक्तित्व उपपादनञ्च इत्येते विषयाः अत्र अस्माकम् अद्यतन पाठे मुख्याः भवन्ति। एतान् अधिकृत्य अध्यापयिष्यामि। तत्र सर्वप्रथमं कारक विभागः, ततः प्राग् अस्माभिः संगतिः चिन्तनीया अस्य पाठस्य पूर्वतन पाठस्य च। इतः पूर्वं भवद्भिः दशलकारादि निर्णयाख्ये पाठे तत्तल्लकारस्य कोऽर्थः इति पठितमासीत्। एवञ्च धातु प्रकृतिकानां लकाराणां के अर्थाः इति निरूप्य अस्मिन् पाठे प्रातिपदिक प्रकृतिक सुपामर्थाः उच्यन्ते। यद्यपि प्रातिपदिकार्थः कः इति एतावता न निरूपितं, यथा लकार प्रकृतिभूतं धात्वर्थं निरूप्य ततः तस्माद् विधीयमानानां लकाराणाम् अर्थान् न्यरूपयत् ग्रन्थकारः, तद्वदत्रापि आदौ प्रकृतिभूतं प्रातिपदिकार्थं वर्णयित्वैव ततः विधीयमानानां सुपामर्थ निरूपणम् उचितम्। तथापि ग्रन्थकारेण कुतो अस्य क्रमस्य भङ्गः कृतः इति चेत् नामार्थस्य लघुभूत विषयत्वात् सुभर्तस्य च वैपुल्यात् तत्तत् शास्त्रकारैः एतद्विषये एव बहुविचारितत्वात् प्रसिद्धत्वाच्च इदं व्याख्यातं पूर्वम्। तस्मादेव सर्वे हतः कारक प्रक्रियायाम् इति उक्तिः चरितार्थी भवति। यतः कारक निरूपणं न सामान्य विषयः। तस्मात् बहुभिः शास्त्रकारैः मतमतान्तरं प्रस्तूय तत्र बहुधा विचारितमस्ति। तस्मात् अस्य प्रकरणस्य पूर्वमेव आरम्भः कृतः ग्रन्थकारेण इत्यपि वक्तुं शक्यते। यद्यपि अत्र शास्त्रे आलोचनीयाः बहवः अंशाः वर्तन्ते, तथापि कारकार्थस्य निरूपणे सर्वेषामपि पक्षपात इव दृश्यते। यथा धात्वर्थनिरूपणे, धात्वर्थनिरूपणेपि सर्वे नैयायिकाः मीमांसकाः बहुधा प्रयतन्ते। तद्वत् कारकनिरूपणेपि तेषां तथैव मतिः प्रवर्तते। किञ्च विदुषां मनोरञ्जको भवति, व्युत्पत्तिदायकश्च भवति अयं विचारः। यद्वा एवमपि वक्तुं शक्यते यद् धात्वर्थक्रियायाम् अन्वयो भवति कारकाणां समेषामपि। अर्थात् शाब्दबोधवर्णनवेलायां धात्वर्थक्रियायां कारकत्वेन अन्वयः उच्यते सुबन्तानां। तत्र कर्तृकर्मत्वाद्यर्थाः विभक्तिद्योत्याः एव, तथापि तादृश कर्तृकर्मरूप भिन्न धर्म निरूपणाय तु अस्त्येव उपयोगः तत्तद्विभक्तीनाम्। अतः तत्र कः प्रथमार्थः, कः द्वितीयार्थः इत्यादि रीत्या विचारस्य करणीयत्वात् तत्र च प्रातिपदिकार्थापेक्षया विभक्तिद्योत्यस्यैव प्राधान्यात् स एव आदौ विचार्यते। यद्यपि पंचकं प्रातिपदिकार्थः इति परमसिद्धान्ते शब्दे उच्चारिते स्वार्थ द्रव्य लिंग संख्या कारकाणां क्रमिकोपस्थितिः भवति। तेन कारकोऽपि तत्र उपस्थितः, तथापि तत्पक्ष निरूपण वेलायां प्रत्येकं विभक्त्यर्थस्य निरूपणस्य तत्र अप्रकृतत्वात् तत्र अनुपयोगाच्च अत्रैव निरूप्यते विभक्त्यर्थः।
एतेन एतेन नामार्थ निरूपणात् प्राक् नामार्थ प्रकृतिक सुबर्थस्य पूर्व निरूपणे अपि न कापि असंगतिः। यद्वा अयं पक्षः इतोपि तत्र किमर्थम् अस्यैव प्रकरणस्य आरम्भः नामार्थात् प्राक् कृतः इति इयं युक्तिः इतोपि युक्ततरा भवति। यद्वा धात्वर्थं निरूप्य तत्प्रकृतिकः यः लकारः प्रत्ययः तदर्थ निरूपणञ्च दशलकारार्थ प्रकरणे कृतम्। इदानीं तु प्रत्ययस्य स्मरणात् स्मृतस्य उपेक्षा अनर्हत्वरूप प्रसंगसंगत्या सुबाख्य प्रत्ययस्य अर्थनिर्णयं कुरुते ग्रन्थकर्ता इति सर्वं सुसंगतम्। अस्तु, प्रकृतमनुसरत्य अग्रे विचारयामः यत् पाठे अस्मिन् के मुख्यांशाः इति पूर्वं सूचिताः पुनः स्मारयामि। नाम कति कारकाणि भवन्ति इति कारकविभागः अत्र कृतः। किं नाम कारकत्वं, तदेव च स्वातन्त्र्यं। तत्र प्रथमा विचारः प्रथमायाः कारकविभक्तित्वसम्पादनम् एवं सम्बोधनविभक्त्यर्थः तस्याः अनुवादविषयत्वं कारकविभक्त्यर्थ सम्पादनम् इत्यादि विषयाः अत्र मुख्याः भवन्ति अस्माकं। तत्र प्रथमः अंशः भवति कारकविभागः। तत्र आदौ ग्रन्थकारः कति कारकाणि इति निरूपयितुं कारिकया तत् संगृह्णाति। अथ कारकाणि निरूप्यन्ते इत्युक्त्वा तत्र प्रथमा पंक्तिः भवति पुस्तके मूले कारकाणि निरूप्यन्ते इति। अथ कारकाणि निरूप्यन्ते तथा हि कर्ता कर्म च करणं संप्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि षट्। अनया कारिकया स्पष्टं यत् कारकाणि हि षट् संख्याकानि। तानि च कर्तृकर्म करण संप्रदानापादानाधिकरण भेदात् षडिति। तत्र किं नाम कर्तृत्वादिकम् इति विशेष जिज्ञासायाः प्राक् सामान्य ज्ञानमन्तरा न विशेष विषयिणी जिज्ञासा उत्पद्यते इति आदौ कारकाणि कानि इति उद्देश्य कथनं कृत्वा कारक सामान्य लक्षणमादौ कथयति ग्रन्थकारः। ततः कारक सामान्यं नाम किमिति ज्ञाते किं नाम कर्तृत्वादिकमिति विशेष जिज्ञासा शमनाय तत्तत्प्रकारकस्य विचारः करिष्यते। अतः आदौ किं नाम कारकत्वम् इति जिज्ञासा शमनाय भाष्यसम्मतं कारकलक्षणं कथयति। क्रियानिष्पादकत्वं कारकत्वमिति तच्च कर्त्रादीनां षण्णामपि भवति। नाम षट्सु अपि कारकेषु कारकत्वं नाम षट्सु अपि कर्म कर्तृकर्म इत्यादिषु सर्वत्रापि कारकत्वम् इति सामान्यधर्मः सर्वत्र भवति इत्यभिप्रायः। क्रियायाः निष्पादकत्वम् इति लक्षणं खलु कृतं। तत्र निष्पादकत्वं नाम उत्पादकत्वम् एवञ्च क्रियायाः उत्पादकत्वं कारकत्वम् इति। इदं हि लक्षणं कारके इति सूत्रभाष्यात् लब्धार्थक अनुवादपरम्। तथा हि तत्र भाष्ये कारक इति संज्ञानिर्देशश्चेत् संज्ञिनोऽपि निर्देशः कर्तव्यः। साधकं निर्वर्तकं कारक संज्ञं भवति इति वक्तव्यम्। इतरथा हि कर्म संज्ञा प्रसंगश्च अकथितस्य ब्राह्मणस्य पुत्रं पन्थानं पृच्छतीति इत्युक्त्वा ततः अग्रे नैष दोषः कारक इति महतीयं संज्ञा क्रियते संज्ञा च नाम यतो न लघीयः कुत एतत् लघ्वर्थं हि संज्ञाकरणं तत्र महत्याः संज्ञायाः करणे एतत् प्रयोजनम् अन्वर्थ संज्ञा यथा विज्ञायेत करोतीति कारकं करोति क्रियां निर्वर्तयति निष्पादयति इत्यर्थः। एवञ्च अनेन भाष्येण भवद्भिः स्पष्टं ज्ञातं स्यात्। नाम तत्र संज्ञा निर्देशः कृतश्चेत् संज्ञनिर्देशः कर्तव्यः इत्यादिकम् उपपाद्य ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इत्यत्र ब्राह्मणस्य कारकत्वं स्यात् इत्यादि विषयाः आलोचिताः। तत्सर्वम् अग्रेपि विचार्यते। कारकत्वं नाम किम् इत्येव प्रसंगे अस्माभिः तस्य सर्वस्यापि कथ्यते। एवञ्च करोति क्रियां निर्वर्तयति निष्पादयति इत्यर्थः तत्र भाष्यात् लब्धः। तदेव स्वीकृत्य
क्रियानिष्पादकत्वं कारकत्वम् इति ग्रन्थकारेण उक्तम्। एवञ्च निष्पादकत्वं नाम उत्पादकत्वं जनकत्वम् इति। जनकत्वं च अत्र कारणरूपं विवक्षितम्। कारणत्वं हि अन्यथा सिद्धिशून्यत्वे सति कार्यनियतपूर्ववृत्तित्वम् इति शास्त्रकारैः उक्तम्। तथा च यदुक्तमासीत् ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इत्यत्र ब्राह्मणस्य कारकत्वापत्तिः इत्युक्ते न, तत्र ब्राह्मणस्य कारकत्वं न भवति, पुत्रेण अन्यथा सिद्धत्वात् तस्य कारकत्वाभावात्। क्रियाजनकत्वादेव येषां कारकाणां क्रियायामेव अन्वयः, तस्मात् क्रियान्वयित्वं कारकत्वम् इत्यपि वादः शास्त्रे प्रवृत्तः। एवमुक्त्वा मनसि काचित् शङ्का उत्पद्यते, नाम ग्रन्थकारेण किम् उक्तं? कारकत्वं कर्तृकर्मादीनां षण्णामपि वर्तते इत्युक्तं। तत् कथं सङ्गच्छेत? यतः करोतीति कारकमिति नुल् प्रत्ययस्य कर्तर्यर्थे प्रसिद्धत्वात् पाणिनिना एव कण्ठतः प्रोक्तम्। तत्र नुल् तृचो इति कर्तरीकृत इत्यधिकारे वर्तते। तस्मात् नुल् प्रत्ययस्य कर्तर्यर्थे शक्तिः, तस्मात् तस्मिन् अर्थे प्रसिद्धत्वात् कर्मकारकं करणकारकम् इत्यादि व्यवहाराः कथम् उपपादनीयाः? किञ्च एकस्य कारकस्य संप्रदान संज्ञा तस्यैव कारकमित्युक्त्वा कर्तृत्वं च उच्येत, तर्हि संज्ञासाङ्कर्यदोषः आपतति खलु इत्युक्ते अत्र समाधानम् एवमस्ति। कारके इति अधिक्रियते, कारके इति व्यत्ययेन प्रथमार्थे सप्तमी, तेन प्रतिसूत्रं वाक्यं भित्त्वा नाम योग विभागं कृत्वा अथवा वाक्यभेदेन कारक संज्ञा विधीयते। तदित्थम् अपाये ध्रुवं कारक संज्ञं स्यात्। प्रथमं तावत् अपाये ध्रुवं कारक संज्ञं स्यात्, ततो अपादान संज्ञम् इति तथा वाक्यभेदेन तत्र संज्ञा द्वयमपि विधीयते। आदौ सामान्य संज्ञा कारक संज्ञा, ततः विशेष संज्ञा अपादान संज्ञा इति। सा च संज्ञा अधिकारबलात् सर्वेषु कर्मादिषु अवतरन्ती तत्तत्कारकस्य कर्मादि संज्ञां कारक संज्ञां च सम्पादयति। संज्ञा सांकर्यं तु न शङ्क्यमत्र। कुतः? संज्ञा विषये बाध्यबाधक भावो नास्ति इति सिद्धान्तात्। अथवा वाक्यभेद रूप क्लेशः भवताम् अस्ति चेत् कारके इति यथाश्रुतार्थः स्वीक्रियताम्। सप्तमी एव, परन्तु प्रथमार्थे इति नास्ति, विषय सप्तमीयम् इति उच्यताम्। तथा सति कारक शब्दः अत्र क्रियापरः इति भाष्ये उक्तः। कारक शब्दः क्रियापरः करोति कर्तृकर्म व्यपदेशान् इति भाष्ये तथा व्युत्पत्ति प्रदर्शिता, तस्मादेवं ज्ञायते कारक शब्दः अत्र क्रियापरः। तदुक्तं भाष्ये कारके इति सूत्रभाष्ये एव यावत् ब्रूयात् क्रियायामिति तावत् कारके इत्युक्त्वा तत्र व्याख्याने क्रियायां विषये इत्यर्थः। विषयत्वं च जनकत्वेन तेन अपाये यद्ध्रुवं क्रियाजनकं तत्कारकम् अपादान संज्ञं स्यादिति योजना कार्या। अत्र च पक्षे वाक्यभेदः न कल्पनीयः इति लाघवं वर्तते। अनया रीत्या सर्वेषामपि कर्तृादीनां कारकत्वोपपत्तिः सूपपादा। अधुना कारकत्वं नाम किं? सर्वत्र कारकेषु षट्सु अपि कारकेषु कारकत्वं वर्तते इति प्रतिपाद्य प्रथमं भवति कर्तृत्वमिति, कर्तृकारकमिति। तत्र कर्तृत्वविचारः अधुना प्रस्तूयते। तेषु षट्सु कारकेषु कर्तृत्वस्य लक्षणम् उक्त्वा तत्सम्बद्धो विचारः एवं प्रवृत्तः ग्रन्थे। प्रकृतधातुवाच्य व्यापाराश्रयत्वं कर्तृत्वम्। अधुना मूले यदुक्तं तत् कथयामि। प्रकृतधातुवाच्य व्यापाराश्रयत्वं कर्तृत्वं धातुनोक्तक्रिये नित्यं कारके कर्तृतिष्यते इति हरियुक्तेः, नाम हरिणा तथा उक्तं वाक्यपदीये।
अन्यकारकनिष्ठो व्यापारस्तु न धातुवाच्यः यथा वह्निना पचति इत्यत्र वह्निनिष्ठः प्रज्वलनादिः अन्यकारकनिष्ठ व्यापाराश्रयस्य कर्तृत्ववारणाय धातुवाच्य इति तत्रोक्ते तु कारकमात्रे प्रथमैव तिङ्समानाधिकरणे प्रथमा अभिहिते प्रथमा इति वार्तिकद्वयात् इति एतावत्पर्यन्तं मूलग्रन्थस्य अनुवादः मया कृतः। अधुना अस्य सर्वस्यापि संगमनं क्रियते। तत्र कर्तृलक्षणसमन्वयः क्रियते आदौ देवदत्तः पचति इत्यत्र। तत्र प्रकृतधातुवाच्य व्यापाराश्रयः इत्युक्तं खलु। तत्र प्रकृतधातुः वर्तते देवदत्तः पचति इति वाक्ये पच धातुः। तद्वाच्यः यः व्यापारः विक्लत्यनुकूलः व्यापारः तद्व्यापाराश्रयः भवति देवदत्तः यतः व्यापारोऽयं देवदत्तनिष्ठः। अतएव व्यापाराश्रयत्वात् देवदत्तस्य कर्तृसंज्ञा इति तस्मादेव अन्यत्रापि अस्माभिः व्यापाराश्रयः कर्ता फलाश्रयः कर्म इति एवम् उच्यते। अत्र यदा स्थाली पचति काष्ठानि पचन्ति इत्यादि विवक्षया वाक्यानि प्रयुज्यन्ते लोके तथापि प्रयोगाः सन्ति तदा तत्तद्वाक्ये तत्तद्धातुपात्त व्यापाराश्रयत्वात् स्थाल्यादीनामपि कर्तृत्वं सिद्ध्यति। यद्यपि देवदत्तः स्थाल्याम् ओदनं पचति काष्ठैः ओदनं पचति इत्यत्र तेषां करणत्वम् अधिकरणत्वम् इत्यादिकम् अस्ति परन्तु यदा तु विवक्षा एवम् अस्ति स्थाली पचति काष्ठानि पचन्ति कर्तृत्व विवक्षा वर्तते तदानीं कथम् इत्युक्तौ तत्तद्वाक्ये तत्तद्धातुपात्त व्यापाराश्रयत्वात् स्थाल्यादीनां कर्तृत्वं वक्तव्यम्। किमत्र प्रमाणम् इत्युक्ते कारके इति सूत्रभाष्यमेव तत्र प्रमाणं भवति। तत्र उक्तम् एवं तर्हि स्थाली स्थे यतने पचिना कथ्यमाने स्थाली स्वतंत्रा कर्तृस्थे यत्ने कथ्यमाने परतंत्रा। अनेन च भाष्येण एकदा एककारकस्थ व्यापारस्यैव धातुवाच्यत्वं बोध्यते। एवञ्च विवक्षा वशादेव कर्तृत्वं करणत्वादिकं बोध्यं तदेव च स्वातन्त्र्यमपि स्वतन्त्रः कर्ता इति अनुशासनात्। तदुक्तं कैयटेन कारके इति सूत्रभाष्ये प्रदीपे सर्वेषां कारकाणां साध्यत्वेन साधारणी क्रिया ततश्च सर्वेषां तस्याः कर्तृत्वम् अवान्तर व्यापार रूप विवक्षायां तु करणत्वादिकं यथा वाक्यपदीयेपि उक्तं निष्पत्ति मात्रे कर्तृत्वं सर्वत्रैवास्ति कारके व्यापार भेदापेक्षायां करणत्वादि संभवः इति। अर्थस्तु स्पष्ट एव निष्पत्ति मात्रे सर्वत्रैव कारके कर्तृत्वम् इष्यते व्यापार भेदापेक्षायां तु करणत्वादि संभवः भवति इति स्पष्टः सुस्पष्टः अयम् अर्थः। उदाहरणेन इतोपि स्पष्टं भविष्यति। यथा मातापित्रोः अपत्योत्पादने कर्तृत्वं भेदविवक्षायाम् अयमस्याम् इयमस्मात् जनयति इत्यधिकरणत्वाद्यवस्थायां न भवति। स्वतंत्रः कर्ता इत्यत्र कारकत्वादेव स्वातन्त्र्ये लब्धे पुनः स्वतंत्र विधिः नियमार्थः भवति। तेन स्वातन्त्र्यमेव यस्य कर्तृसंज्ञा तस्य स्वातन्त्र्यमेव यस्य तस्य कर्तृसंज्ञा इति न तु पारतन्त्र्य सहित स्वातन्त्र्ययुतस्य। अयमाशयः वस्तुतः वाक्यपदीये एव व्यक्तः यः प्रदीपकारेण उक्तः सर्वोपि आशयः तत्र अस्ति हेलाराजेन तत्र व्याख्यातञ्च तदेव प्रदीपे अनुदितः। तत्र हि दृष्टान्तेन समीचीनं दृष्टान्तं वर्तते अयमस्याम् इयमस्माद् इति भेदो विवक्षया इति कारिकां व्याख्यन् साधनसमुद्देश्ये पुत्रजनने मातापितरौ पुत्रं जनयतः तदा तयोः उभयोः कर्तृत्वं यदा तु पिता अस्यां पुत्रं जनयति नाम प्रथमं वाक्यं भवति मातापितरौ पुत्रं जनयतः तत्र उभयोः कर्तृत्वम् उच्यते। यदा तु पिता अस्य पुत्रं
पिता अस्यां पुत्रं जनयति तदा पितुः कर्तृत्वं, यदा तु इयं नाम माता इयम् अस्मात् पुत्रं जनयति तदा मातुः कर्तृत्वम् इति। अनया रीत्या एक एव व्यापारः यदा तत्तदाश्रयभेदेन प्रकृतधातुवाच्यः तदा तत्तद्धात्वर्थव्यापाराश्रयस्य कर्तृत्वम् इत्याशयः। अतएव विवक्षातः कारकाणि भवन्ति इति वादोऽपि आगतः। अत्र यद्यपि एकदैव सर्वेषां कारकाणां ते ते व्यापाराः भवन्ति, परन्तु धातुवाच्य व्यापाराश्रयस्यैव कर्तृत्वम् उच्यते। अतएव अन्येषां ये व्यापाराः न धातुवाच्याः तदा न तेषां कर्तृत्वम्। यदा तु यस्य कारकस्य व्यापारः धातुवाच्यः भवति तदा तस्मिन् व्यापारे स्वातन्त्र्यात् स्वतन्त्रः कर्ता इति सूत्रेण कर्तृत्वं धातुना च अभिहितत्वात् प्रथमा च भवति। धातुना इत्युक्ते धातोः यः प्रत्ययः कृतः तिङ् प्रत्ययः, तस्मात् तन्नियमयति वार्तिकद्वयं। तिङ् समानाधिकरणे प्रथमा, अभिहिते प्रथमा इति। अनुक्ते तु कर्तरि कर्तृकरणयोस्तृतीया इति सूत्रात् तृतीया भवति। अनेन कारकमात्रे कर्तृर्थे प्रथमा भवति इत्यर्थः सिद्धः वार्तिककारमते। नाम कारकमात्रे इति जागरूकतया श्रुतं, यतोहि इतः परं सूत्रकारमतम् अस्माभिः प्रस्तूयते। तत्र प्रथमार्थः प्रातिपदिकार्थः इति सूत्रकाराभिमतम्। कारकमात्रं प्रथमार्थः इति वार्तिककारमतम्। एवञ्च सूत्रकारमते तु कर्तृकर्माद्यर्थक प्रत्ययेन कर्त्रादेः उक्तत्वात् प्रथमायाः प्रातिपदिकार्थ एव अर्थः इति प्रथमाविषये सूत्रकारमतं वर्तते। तस्य च आख्यातकर्त्रादीना अभेदान्वयेन प्रथमार्थस्य कारकत्वम्। अतएव आख्यातार्थद्वारक क्रियान्वयात् तदर्थस्य क्रियाजनकत्वाद् अस्याः कारकविभक्तित्वेन व्यवहारः। यतः यदा प्रातिपदिकार्थः इति उच्यते चेत् कारकविभक्तित्वेन नाम प्रथमायाः कारकत्वं कथं स्यात् तदर्थम् इयम् उक्तिः। चैत्रो भवति इत्यत्र एकत्वावच्छिन्न चेत्राभिन्नकर्तृक भवनम् इति बोधः। आख्यातकृदादीना कर्त्रादेः अभिधानेपि प्रथमानुद्भूत कर्तृत्वादिशक्तिः प्रतिपाद्यते इति तात्पर्यम्। कर्माख्याते तु चैत्रेण ग्रामो गम्यते इत्यत्र चेत्रकर्तृक व्यापारजन्यः एकत्वावच्छिन्न ग्रामाभिन्न कर्मनिष्ठः संयोगः इति बोधः। अयञ्च शाब्दबोधः यदा कर्तरि अभिधानं भवति, अभिहिते प्रथमा भवति, यदा कर्मणः अभिधानं भवति तदा कर्मणि प्रथमा विधीयते इति एतदर्थं शाब्दबोधोऽपि यत्र प्रदर्शितः। व्यापार मुख्य विशेषक शाब्दबोधः अस्माकं वैयाकरणानां मते भवति। तत्सर्वं विविच्य इतोपि कथयामि। प्रथमा विधायके प्रातिपदिकार्थलिंग परिमाणवचन मात्रे प्रथमा इति सूत्रे कारकवाचक पदाभावात् प्रातिपदिकार्थ एव प्रथमार्थः। वार्तिकद्वये तु तिङ् समानाधिकरणे प्रथमा, अभिहिते प्रथमा इत्यत्र उभयत्रापि कारकवाचक प्रथमार्थ बोधक शब्द उपादानात् उक्तकारकमात्रं विभक्त्यर्थः इति निश्चीयते। सूत्रे तु कारकवाचक पदाभावात् प्रातिपदिकार्थ एव प्रथमार्थः इति उच्यते। यद्येवं तर्हि सूत्रकारमते प्रथमान्त पदघटित प्रयोगे कथं कर्तृत्वादेः भानम् इति चेत् कर्तृकर्माद्यर्थक प्रत्ययेन कर्त्रादेः उक्तत्वात् तत्तत्कारकार्थ तिङ्कृद्भ्यां कर्तृत्वादीनां भानमिति एवमर्थः। एवमुक्ते सत्यपि सूत्रकारमते प्रथमार्थस्य कथं कारकत्वं, कर्तृत्वादीनां भानं तु भवति परन्तु कारकत्वमेव कथम् इति चेत् आख्यातकर्त्रादीना नाम आख्यातेन अभिहित
कर्त्रादि कारकेण अभेदान्वयेन प्रथमार्थस्य कारकत्वम् उच्यते। अतएव प्रथमार्थस्य कारकत्वादेव कारक विभक्तित्वेन व्यवहारः। किंच प्रथमान्तार्थस्य क्रियायाम् अन्वयाभावेन क्रियाजनकत्व अनुपपत्या क्रियाजनकत्व रूपं कारकत्वं क्रियान्वयित्वेनैव साध्यते। तत्र आख्यातार्थस्य क्रियाजनकत्वात् क्रियाजनकस्य क्रियायामेव अन्वयोचित्येन कारकत्वे सति तदभेदेन प्रथमान्तार्थस्यापि क्रियाजनकत्वाद् अस्याः कारकविभक्तित्वेन व्यवहारः। एतस्याः प्रातिपदिकार्थ प्रयोजिकायाः प्रथमायाः कारकत्व व्यवहारादेव शाब्दबोधे चैत्रकर्तृक पाकानुकूलः व्यापारः इति प्रथमान्तार्थस्य कर्तृत्वादि कारकत्व व्यवहारः उपपद्यते। तथा हि चैत्रो भवति इत्यत्र एकत्वावच्छिन्न चैत्राभिन्न कर्तृकं भवनम् इति बोधः जायते। अत्र चैत्राभिन्न कर्तृकम् इत्यादिना यदुक्तं कर्तृत्वम् इति तस्य कर्तृत्वं सूचितं तेन चैत्राभिन्न कर्तृकम् इति। भवति हि तिङ् प्रत्ययेन अभिधानात् कर्तुः। भवति इति नाम भवति इत्यत्र यः तिङ् प्रत्ययः वर्तते तेन तिङ् प्रत्ययेन तस्य अभिधानं कृतं कर्तुः। अत एव उक्तम् आख्यात कृदादीना कर्त्रादेः अभिधान इत्यादि। अयञ्च शाब्दबोधः अस्मन्मते व्यापार मुख्य विशेष्यकत्वादेव व्यापारश्च क्रिया सा च धातुपात्ता इति धात्वर्थ प्रकरणे इतः प्रागेव निरूपितम् अस्माभिः। कर्माख्यातस्थले तु चैत्रेण ग्रामो गम्यते इत्यत्र चैत्रकर्तृक व्यापारजन्य एकत्वावच्छिन्न ग्रामाभिन्न कर्मनिष्ठः संयोगः इति बोधः भवति। कथं बोधः? पुनः श्रूयताम्। चैत्रकर्तृक व्यापारजन्यः एकत्वावच्छिन्न ग्रामाभिन्न कर्मनिष्ठः संयोगः इति बोधः जायते चैत्रेण ग्रामो गम्यते इति वाक्यात्। अत्र अन्वयोपपत्तिस्तु एवं भवति। नाम शाब्दबोधः कथं वर्णनीयः इति चैत्रपदोत्तर तृतीयायाः चैत्रेण इत्यत्र तृतीया श्रूयते तस्याः तृतीयायाः आश्रयः अर्थः कर्तरि तृतीया विधानात् कर्तृकरणयोस्तृतीया इति। तत्र अभेदेन चैत्रपदार्थस्य अन्वयः आश्रयस्य च निष्ठत्व संबंधेन धात्वर्थ व्यापारे अन्वयः कर्म प्रत्ययार्थोपि आश्रयः भवति। तत्र अभेदेन ग्रामस्य अन्वयः आश्रयस्य च वृत्तित्व संबंधेन संयोगे अन्वयः संयोगे एव व्यापारस्य जन्यत्व संबंधेन अन्वयः आख्यातार्थेकत्व संख्यायाः समवायेन ग्रामे अन्वयः। तस्मात् समुदितस्य एतादृशः अर्थः फलितः। एवं कर्म प्रत्यय स्थले व्यापार विशिष्ट फल विशेष्यक एव शाब्दबोधः न व्यमते। तन्मते विशिष्ट शक्ति स्वीकारात् तथा च फलावच्छिन्न व्यापारः व्यापारावच्छिन्न फलं धात्वर्थः इति धात्वर्थ प्रकरणे विस्तरेण विवेचनं कृतमासीत्। एवञ्च कर्तृप्रत्ययस्थले तु फलविशिष्ट व्यापार विशेषक बोधः इत्येतत् सर्वं प्राङ् निरूपितमेव। ततः भवद्भिः पुनः अवगम्यताम्। एतावता प्रथमायाः कारक विभक्तित्व उपपादनं कृतं। तत्र वार्तिककारस्य सूत्रकारस्य च मतभेदः आसीत्। उभयोः पक्षयोः कथं प्रथमायाः कारक विभक्तित्वं संभवति इति निरूपितम्। अतः परं संबोधन विभक्त्यर्थः उच्यते। एवञ्च प्रथमायाः कारक विभक्तित्वं संसाध्य संबोधनस्य कारक विभक्तित्वं कथं भवति इति पश्यामः अधुना। संबोधन प्रथमार्थस्यापि अनुवाद्यत्वेन उद्देश्यतया युष्मदर्थाभेदेन विधेय क्रियायाम् अन्वयात् क्रियाजनकत्वरूप कारकत्वं देवदत्त त्वङ्गच्छ इत्यादौ अभिमुखी भवत् देवदत्ताभिन्न युष्मदर्थोद्देश्यक प्रवर्तनादि विषयः गमनम् इति बोधः। इदं
पंक्तिद्वयं मूले वर्तते। किम् अनेन अभिप्रेतं ग्रन्थकारेण पंक्तिद्वयेन तत् सूचयामि, प्रतिपादयामि। संबोधने च इति सूत्रानुसारेण प्रातिपदिकार्थयुक्त संबोधनमपि प्रथमार्थः। इह प्रथमा स्यात् संबोधने च इति सूत्रं भवद्भिः कौमुद्यां पठितं स्यात्। इह प्रथमा स्यात् इति तत्र अर्थः उक्तः। एवञ्च प्रातिपदिकार्थयुक्त संबोधनमपि प्रथमार्थः भवति। तत्र क्रियोत्पादकत्वाभावात् साक्षात् क्रियायां कथम् अन्वयः भवेत् इति अत्र प्रश्नः। एवञ्च क्रियोत्पादकत्वाभावात् कथं तस्याः कारकत्वम् इति चेत् उच्यते संबोधनस्य अर्थः भवति अनभिमुखस्य अभिमुखीकरणमेव। फलञ्च कार्ये प्रवृत्तिः तस्मान् निवृत्तिर्वा। अभिमुखीकरणं नाम अधुना भवन्तः अन्यत्र पश्यन्ति, तदानीं मया नो चेत् भवत्सु कश्चन छात्रः रामः अस्ति इति मन्यताम्। सः अन्यत्र पश्यन् अस्ति, झटिति मया हे राम इति कथिते सति सः अन्यत्र प्रवृत्तः आसीत्। ततः तस्य तस्मात् कार्यात् निवृत्तिः जाता, मदुक्त कार्ये च प्रवृत्तिः जाता, नाम अभिमुखीकरणं जातम्। अधुना सः मां पश्यति, हे राम इति उक्ते। तदेव सुलभोऽयं विषयः, नाम अनभिमुखस्य अभिमुखीकरणमेव संबोधनार्थः भवति इति। तस्य फलं तु कार्ये प्रवृत्तिः तस्मान् निवृत्तिर्वा। इयञ्च संबोधन विभक्तिः अनुवाद्य विषया। किं नाम अनुवाद्यत्वम् इति द्रष्टव्यम् अधुना। अनुवाद्यत्वं हि प्रथमतः विद्यमानस्य सिद्धस्य वा वक्त्राभिमुखीकरणमेव। तदुक्तं हरिणा वाक्यपदीये सिद्धस्याभिमुखी भावमात्रं संबोधनं विदुः प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते। सिद्धस्य अभिमुखी भावमात्रं संबोधनं विदुः प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते इति। अनया कारिकया स्पष्टं यत् क्रियासु विनियोगफलकोऽभिमुखी भावः संबोधनमिति। कारिकायां सिद्धस्य इत्यनेन संबोधनस्य अनुवाद्यत्वं, विनियुज्यते इत्यनेन च प्रवर्तनाविषयक क्रियासंबन्धः तस्याः बोधितम्। एवञ्च संख्यायाः इव संबोधनस्य प्रकृत्यर्थे रामादौ आश्रयत्वसंबन्धेन अन्वयः भवति। प्रकृत्यर्थस्य च स्वोद्देश्यकत्वसंबन्धेन साक्षात् विद्यर्थप्रवर्तनायाम् अन्वयः। तद्द्वारैव प्रवर्तनाविषयीभूतक्रियायाम् अन्वय अङ्गीकारश्च। परंपरया अन्वय स्वीकारादेव नामार्थधात्वर्थयोः भेदेन साक्षात् अन्वयः व्युत्पन्नः इति व्युत्पत्तेरपि न विरोधः। प्रवर्तनायाश्च विषयत्वसंबन्धेन गमनादिक्रियासु अन्वयः। तथा च देवदत्त गच्छ इत्यादौ अभिमुखी भवत् देवदत्ताद्युद्देश्यक प्रवर्तनाविषयो गमनम् इति बोधः जायते। एवं प्रथमायाः संबोधन प्रथमायाश्च कारकत्वं निरूप्य प्रथमार्थस्य कारकत्वे प्रमाणमधुना प्रदर्शयति ग्रन्थकारः। आश्रयोवधिरुद्देश्यः सम्बन्धः शक्तिरेव वा यथा यथं विभक्त्यर्थाः सुपाङ्कर्मेति भाष्यतः इति कारिका वर्तते। भट्टोजी दीक्षित प्रणीतायाः एतस्याः कारिकायाः संक्षेपतः अर्थः एवं भवति। आश्रयः द्वितीया तृतीया सप्तमीनाम् अर्थः, अवधिः पंचम्यर्थः, उद्देश्यः चतुर्थ्यर्थः, संबंधः षष्ठ्यर्थः इत्येते अंशाः सर्वेपि सुपाङ्कर्मादयोऽप्यर्थाः इत्यादीनां प्रवृत्ताद् भाष्यात् सिद्ध्यन्ति। एतेन शक्तिः नाम धर्मः विभक्त्यर्थः इति सिद्धम्। अपि च विभक्तीनां धर्म्यर्थः इत्यंशे भाष्योक्ता कारिका प्रमाणं, नाम विभक्तीनां धर्मोपि बोध्यते विभक्तिभिः, धर्मी अपि बोध्यते इति उभयतावादः वर्तते। उभयस्मिन् पक्षे तत्र प्रमाणानि सन्ति। तत्र बहुविस्तरेण ग्रन्थे नोपपादितं भवताम् अपेक्षितं यावदत्र उच्यते। एवञ्च विभक्तीनां धर्म्यर्थ इत्यंशे भाष्योक्ता इयं कारिका प्रमाणं भवति। यथा
सुपांकर्मादयोप्यर्थाः संख्या चैव तथा तिङां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति। एवञ्च उपरितनश्लोके भाष्यकृता स्पष्टमेव उक्तं यत् सुपां सुविभक्तीनां कर्मादयो अर्थाः भवन्ति। यदि धर्मवाचकत्वं भाष्यकृता अभिप्रेतं स्यात् तदा सुपां कर्मत्वादयोप्यर्थः इत्येव वदेत्। किं वदेत्? सुपां कर्मत्वादयोप्यर्थः, कर्मादयो अर्थः इति न कथयेत्। तस्मात् कर्मणि द्वितीया इत्यादि सूत्र स्वरसभंगापत्य कर्मार्थक कृत्तद्धितानामपि धर्मवाचकत्व आपत्य सुपां कर्मादयोप्यर्थः इत्यादि भाष्यवचनेन विभक्तीनां धर्मिवाचकत्वमेव न तु धर्मवाचकत्वमिति सिद्धान्तः। एतावता पाठस्तु समाप्तः। अयं प्रथमः पाठः कारकस्य। सम्पूर्णपाठे अस्माभिः यद्यदधीतं तस्य सारः अधुना उच्यते। एवञ्च प्रथमे पाठे अस्मिन् ये विषयाः अधीताः तेषां पुनरेकवारं सिंहावलोकनन्यायेन अतीव संक्षेपेण प्रस्तावः भवतां विषयस्य दृढीकरणाय क्रियते। तथा हि आरम्भे दशलकारार्थ निरूपणानन्तरं कारक प्रकरण आरंभस्य किं बीजम् इति पूर्वस्य अस्य च प्रकरणस्य संगतिः प्रदर्शिता। ततः षट् कारकाणि कानि इति उद्देशकथनं कृतं ग्रन्थकारेण। ततः कर्तृत्वादि कारक विशेष निरूपणात् प्राक् विशेष जिज्ञासां प्रति सामान्यायाः कारणत्वात् कारक सामान्य लक्षणं कथितं। तद्धि क्रियानिष्पादकत्वं कारकत्वम्। अयञ्च अर्थः कारके इति सूत्रभाष्यात् लब्धः। तत्र हि करोति क्रियां निर्वर्तयति इति व्युत्पत्तिः प्रदर्शिता। तदनुसारेण क्रियानिष्पादकत्वम् अथवा क्रियाजनकत्वं कारकत्वम् इति सिद्धान्तः वर्तते। तच्च कारकत्वं कर्त्रादीनां षण्णामपि भवति। तत्र च प्रमाणतया भाष्योक्तः विचारः प्रस्तुतः विस्तरेण। ततः परं कर्तृत्वं च प्रकृतधातुवाच्य व्यापाराश्रयत्वम् इति कर्तृकारकलक्षणं प्रोक्तं। तदेव च स्वातन्त्र्यमित्यपि निरूपितं वाक्यपदीयोक्तदृष्टान्तेन। तत्र कारकमात्रे प्रथमा इति वृत्तिकृन्मतं। सूत्रकृत्तु प्रातिपदिकार्थ एव प्रथमार्थः इति सिद्धान्तयति इत्यपि विस्तरेण विवेचितं। ततः प्रथमायाः कारक विभक्तित्व उपपादनं कृत्वा व्यापार मुख्य विशेषक शाब्दबोध प्रसंगान् निरूपितः। अन्ते च संबोधन विभक्त्यर्थः विचारितः। संबोधन विभक्तेरपि अनुवाद्य विषयत्वात् प्रवर्तना विषयीभूत विधेय क्रियायाम् अन्वयात् क्रियाजनकत्वात् कारकत्वं भवति इति उपपाद्य प्रथमायाः कारक विभक्तित्वादेव आश्रयोवधिरुद्देश्यः संबन्धः शक्तिरेव वा यथा यथं विभक्त्यर्थाः सुपां कर्मेति भाष्यतः इति अभियुक्तोक्तिः। सुपां कर्मादयोप्यर्थाः संख्या चैव तथा तिङां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति भाष्योक्तिश्च संगच्छते। अनेन समाप्तोऽयं पाठः। शुभं भवतु।